ऋषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूप शिपिविष्टप्रकाशनः ओजस्तेजो द्युतिधर प्रकाशात्मा प्रतापनः प्रद्युतिः भानु शशबिन्दुशः क्रोधः वासुदेवो बृहद्भानो अशोकस्तारणस्तारश्रवलक्षणलक्षण्यो लक्ष्मीवार्समितिज्ञयः निक्षरो रोहितो मार्गो हेतुर्दामोदरः सः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवतात्मा महोदधिशयोऽन्तकः अजो महारस्वाभाव्यो हितामित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः। श्रीपदश्री।